भाषते तया माम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परम्पराम्। परम सम्माननीयः व्यासश्री परिपार्श्व महामान्यः सदस्याः उपस्थिताः सुहृद्वर्याः भारती साधन तत्पराः विभिन्न शास्त्रेषु तलस्पर्शि विद्वांसः भवन्तः सर्वे जानन्ति शारदाम्बिकायाः प्रसादात् विदुषां च आशीर्वादात् अस्माकम् अयं कार्यक्रमः इदानीं यावत् प्रचलति। तत्र संस्कृत साहित्यस्य विभिन्न विभागानां यद् वैशिष्ट्यं वर्तते तद् वैशिष्ट्यम् उररीकृत्य शतव्याख्यानानाम् आयोजनं कृतं, यत्र भारतस्य लब्धप्रतिष्ठाः विद्वांसः समागत्य न केवलं भारतस्य भारतात् बहिः अपि ये सन्ति ते अपि समागत्य संस्कृत साहित्यस्य संस्कृत वाङ्मयस्य वैशिष्ट्यम् अत्र पर्यालोचितवन्तः। तत्परवर्तिनि पर्याये केवलमेव काव्यमार्गम् आधारीकृत्य पर्यालोचनं जातम्। तत्र आदौ 50 व्याख्यानानि अस्माभिः पर्यालोचितानि, यत्र प्राचीन कवीनां कृतिषु गवेषणाधारा कथमस्ति, केषु केषु विषयेषु गवेषणं जातं, केषु केषु विषयेषु गवेषणम् अपेक्षते, अर्वाचीनकाले गवेषकाः किम् इच्छन्ति, कथं संस्कृतसाहित्ये तेषां रुचिः स्यात्, तदर्थमेव अयं कार्यक्रमः प्रचलति। अस्मिन् क्रमे अद्य तु 70 व्याख्यानं भविष्यति। तत्र विशेषतः युवानः युवत्यश्च गवेषकाः अध्यापकाः विदुष्यः विद्वांसः अत्र योगदानं कुर्वन्ति। किमर्थमिति कृते तेषां तासाम् उपरि दायित्वमस्ति संस्कृत भाषायाः रक्षणार्थं, संस्कृत भाषायाः पोषणार्थं, संस्कृत भाषायाः प्रचारार्थम्। अस्मिन् क्रमे अस्माभिः सह अद्य युवती विदेशी पण्डिचेरीतः एव लब्धविद्याः अस्माकं प्रियाः सुश्री सस्मिता पति महोदया अस्माभिः सह संयुक्ता। सा तु धर्मशास्त्रस्य विदुषी, तथापि अन्यत्र शास्त्रे तस्याः समधिका रुचिर्वर्तते। सर्वत्रैव प्रवेष्टुं सा इच्छति, तस्याः सामर्थ्यमपि अस्ति। अद्य अस्माकम् उत्कलस्य वरपुत्रीषु अन्यतमाः आचार्यः सदाशिव प्रहराज महोदयः सरल संस्कृत माध्यमेन धर्मशास्त्रीय व्यवस्थाम् अत्र भारतवर्षे प्रचारयितुम्, अपि च काव्यमार्गे विभिन्न देवादेवीनां स्तुतिवाक्यानि स्तोत्राणि अपि विरचय्य अस्माकं पाठकानां सहृदयानां पाठकानां हृदये ते वसन्ति। ते प्रायशः विदुषाम् अत्यन्त प्रियतमः आचार्याः सन्ति। गंगाधर मेहर विश्वविद्यालये बहुदिनं यावत् कार्यं कृत्वा इदानीं लब्धवसराः एव संस्कृतस्य प्रचाराय प्रसाराय निमग्नाः सन्ति। अद्य तेषां विषये पर्यालोचयितुम् अस्माभिः सह सुश्री सस्मिता पतिमहोदया वर्तते। अहम् अनुरुन्धे
इदानीम् अस्माकं ये संयोजकाः सन्ति रायगंज विश्वविद्यालयस्य वरिष्ठाः शाब्दिकाः सहृदयाः काव्यमार्गे अप्रतिहतगतयः आचार्यः प्रशांत कुमार महला महोदयः ते तु कार्यक्रम परिचालयिष्यन्ति। आचार्य हरेकृष्ण सत्पथि महोदयाः असुस्थाः सन्ति तथापि ते आगमिष्यन्ति। तेषां मुखात् वयं तावत् आशीर्वचनं सृष्यामः। प्रमोदचन्द्र मिश्र महोदयाः काव्यिकं स्वागतं व्याहर्तुं समुपस्थिताः सन्ति। अस्माकं सर्वेषां गुरवः अस्माकं मार्गदर्शकाः दत्तप्राणाः संस्कृतस्य कृते आचार्यः प्रोफेसर चक्रधर बेहरा महोदयाः अपि पण्डितचरितः अस्माभिः सह संयुक्ताः सन्ति। बहवः विद्वांसः अद्य सन्ति। भारतवर्षस्य विभिन्न क्षेत्रेषु इमे समागताः सन्ति। नारायण नमोदय महोदयः केरलतः सन्ति। प्रीति पुजारा महोदया अपि सन्ति। चिरंजीव परिडा महोदया, सुनीली देई तु अस्माकं जीएम कलित, दुर्गाशरण रथ महोदया श्रृंगेरी कर्नाटकतः, प्रतिकृष्ण महोदया झारखंडतः, अन्येपि प्रभांशुपाल महोदया सन्ति। शोभा मंडल सुब्र सरकारी में दक्षिण अस्माकं मेदिनापुरतः समागताः सन्ति। उमाकान्त पंडा महोदयः महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्रस्य निर्देशकाः सन्ति। तेपि सन्ति। इदानीम् अनुरुन्धे दुर्गाशरण रथ महोदय आदौ वैदिकमङ्गलवाक्यम् उपस्थापयिष्यन्ति। तदनन्तरं प्रशांत कुमार महला महोदय कार्यक्रमम् अग्रे सारयिष्यन्ति। दुर्गाशरण रथ महोदय। श्री गुरुभ्यो नमः। हरिः ओम्। स्वस्ति न इन्द्रो वृद्धशरो वा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु प्रचोदस्वामरुतः प्रशनीमातरः सुभय्यावानो विदथे सुजग्मो यः अग्निजिह्वामनवसूरचक्षसो विश्वे नो देवा अवसागो मन्निः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवाग्ंसस्तनूभिर्व्यसेम देवहितं यदायुः शतमिन्नु शरदो अन्ति देवायतरानश्चकराजरशन्तनूनाम् पुतरासु यतरो पितरो भवन्ति मानो मध्यारीरिषतायुर्गन्तोः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम्। हरिः ओम्। ओम नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। अयिमान्यः महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्र पक्षतः समायोजितायाः अर्वाचीन काव्येषु गवेषणा धारा इति व्याख्यानमालायाः सभापतयः अस्माकं समेषां गुरवः प्रातस्मरणीयाः भारतायनं विश्वायनं प्रभृतीनां महाकाव्यानां रचयितारः वाग्मिनः छात्रेषु लब्धादराः आचार्याः हरेकृष्ण सत्पथि महोदयाः येषाम् आशीर्वचनेन अयं कार्यक्रमः प्रचलति। भवन्तः सर्वे जानन्ति ते सदैव कार्ये व्यस्ताः सन्ति। अद्य ते असुस्थाः सन्ति इति भवन्तः सर्वे श्रुतवन्तः, तथापि ते अत्र आगत्य अस्माभिः सह संयुक्ताः सन्ति। तेषाम् आशीर्वचनं वयं प्राप्य अग्रे गच्छामः। अस्तु, तेषां महोदयानां चरणकमलयोः आदौ अहं प्रणतिततिः विनिवेदयामि, अपि च अत्र तेषां महोदयानां स्वागतं विदधामि। पुनश्च अस्माकं जे समेषां गुरवः आचार्याः साहित्यशास्त्रेषु लब्धकीर्तयः, न केवलं साहित्यशास्त्रेषु, तत्र योगशास्त्रे वेदशास्त्रादिषु धर्मशास्त्रादिषु कृतभूरि परिश्रमाः अस्माकम् आचार्याः प्रमोदचन्द्र मिश्र महोदयाः ते भवन्ति साक्षात् वाग्देवी स्वरूपाः। तेषां वाणीतः स्वयं वाग्देवी
अस्माकं कृते आशीर्वचनं प्रयच्छति। ते भवन्तः जानन्ति श्लोकव्याजेन अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतं कुर्वन्ति, प्रस्तावनां च उपस्थापयन्ति। तेषां कृते आदौ अहं प्रणतिततिः विनिवेदयामि, व्यासश्री परिवारपक्षतः तेषां स्वागतं करोमि। पुनश्च भवन्तः श्रुतवन्तः अस्माकं कार्यक्रमस्य यथा निर्विघ्नेन परिसमाप्तिः भवेत् तदर्थम् अस्माकं अनुजकल्पः दुर्गा शरणरथ महोदयः प्रति रविवासरम् अस्माभिः सह संयुक्ताः सन्तः वैदिकमङ्गलाचरणं कुर्वन्ति। तेषामपि व्यासश्री परिवारपक्षतः अहं साधुवादं कृतज्ञतां विनिवेदयामि। भवन्तः जानन्ति अयं कार्यक्रमः येषां प्रचेष्टया प्रचलति ते भवन्ति अस्माकं समन्वयकाः आचार्याः बुद्धेश्वर षडङ्गिनः। ते कथं छात्राणाम् उपकारः भविष्यति, इदानीम् एतावत् पर्यन्तम् अस्माकं साहित्य विषये की चर्चा अभवत्। अद्य ते जानन्ति छात्राणां कुत्र कुत्र जिज्ञासा वर्तते इति हेतोः ते अद्य किमपि सामान्यं परिवर्तनं कृत्वा धर्मशास्त्रम् इति चितवन्तः। अत्र धर्मशास्त्रे जे भवन्ति प्रसिद्धाः आचार्याः अस्माकं उत्कलप्रदेशे जे भवन्ति वरपुत्राः आचार्य सदाशिव प्रहराज महोदयाः, तेषां कृतिषु गवेषणाधारा कथं वर्तते अस्मिन् विषये छात्रा अवश्यमेव जानीयुः। एतदर्थं ते अद्य इमं विषयं चितवन्तः। पुनश्च इति हेतुः तेषां महोदयानामपि व्यासश्री परिवारपक्षतः अहं स्वागतं करोमि। पुनश्च अद्य मुख्य आलोचिकारूपेण जे अस्माभिः सह संयुक्ताः सन्ति ताः भवन्ति सुश्री सस्मितापति महोदयाः। इमाः सम्बलपुरे अवस्थितस्य गंगाधर मेहर विश्वविद्यालयस्य संस्कृत विभागे सहायक अध्यापिका रूपेण कार्यं कृतवत्यः कुर्वन्ति। इदानीं भवन्तः श्रुतवन्तः आदौ अस्माकम् आलोचिकाः पण्डिचेरी विश्वविद्यालयतः विद्यां लब्धवत्यः। तासां मन्ये साक्षात् गुरवः अस्माकम् अत्र आचार्याः चक्रधर बेहरा महोदयाः अपि अस्माभिः सह संयोजिताः सन्ति। तेषां महोदयानामपि अहं व्यासश्री परिवारपक्षतः कृतज्ञतां स्वागतं च विदधामि। तर्हि सुश्री सस्मितापति महोदयानाम् अत्र व्यासश्री परिवारस्य ज्ञानमण्डपे अहं साधुवादं कृतज्ञतां विनिवेदयामि, स्वागतं च करोमि। तर्हि भवन्तः जानन्ति कार्यक्रमस्य प्रारम्भे अस्माकम् आचार्याः प्रमोदचन्द्र मिश्र महोदयाः अस्माकं समेषां कृते सुन्दरस्वरेण सुललितस्वरेण श्लोकव्याजेन अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतं कुर्वन्ति। इति हेतोः इदानीम् अहम् अनुरुन्धे अस्माकम् आचार्यान् प्रमोदचन्द्र मिश्र महोदयान् ते कृपया अत्र उपस्थितेभ्यः सर्वेभ्यः औपचारिकरूपेण स्वागतं कुर्वन्तु, अपि च प्रस्तावनाम् उपस्थापयन्तु इति। आचार्यः। चतुर्मुख मुखम्भोज वनहंस वधुर्मम मानसे राजतं नित्यं सर्वशुक्ला सरस्वती परम वन्दनीयाः अध्यक्षपादाः कुलपति प्रवराः अस्माकं सर्वेषां संस्कृत जगति प्राणदातारः आचार्याः हरे कृष्ण शतपथी महोदयाः, जेषाम् आशीर्वादेन अयं कार्यक्रमः प्रचलति। पुनश्च वयं जानीमः अयं यः कार्यक्रमः जायते अत्र इदं वैशिष्ट्यं यत् गवेषणाधारा कथं स्यात् तदर्थं काचित् नवीना दृष्टिः अस्माकं पुरतः समायाति। व्यासश्री ज्ञानदीप व्याख्यानमालायाः द्वितीय भागस्य षट्सप्ततितमं इदं व्याख्यानम्। अत्र आचार्य प्रहराज सदाशिव कृतिषु गवेषणाधारा सदाशिव प्रहराज कृतिषु गवेषणाधारा इति विषयः निर्धारितोऽस्ति। एवं भूताः आचार्याः सदाशिव प्रहराज महाभागाः परम वन्दनीयाः पवित्रतमाः आचार्याः भारतवर्षस्य अस्माकं उत्कलराज्यस्य महान्तः
पवित्रतम हृदयाः सहृदय प्रवराः तेषां विषये अद्य वयं श्रोष्यामः। अस्माकम् आदौ प्राणप्रदातॄणां कुलपति प्रवराणां हरे कृष्ण शतपथि महोदयानां आदौ वयं स्वागतं कुर्मः। संस्कृत श्री वृद्धि हेतो जय सांधीर जतते निशम सहर्षं स्वागतं तेषां श्री हरे कृष्ण धीवतां। संस्कृतस्य श्री वृद्धि भवतु एतदर्थं जे अहर्निशं यतन्ते तादृशाः अस्माकं आचार्याः हरे कृष्ण शतपथि महाभागाः तेषां पादतले प्रणतिततिं विज्ञापयामः। तेषां स्वागतं सुस्वागतं व्याहरामः। पुनश्च बुद्धेश्वर षडंगी महोदयाः एवं भूतस्य कार्यक्रमस्य आदौ एव सर्वविध कर्मकर्तारः तेषां आत्मा भवति व्यासश्री नामकं अनुष्ठानं गवेषणाया नाविन्ये जेषां चेष्टा बलीयसी सादरं स्वागतं तेषां बुद्धेश्वर षडंगिनां। गवेषणायां नाविन्यं भवतु सर्वथा सा प्राचीना कथा वारंवारं सर्वेषां कर्णपथं नामागच्छतु एतदर्थं जे यतन्ते प्रतिरविवासरं अवश्यं कश्चित् नवीनः विषयः अस्माकं दृष्टिपथं समायाति कर्णकुहरं आलोडयति तदर्थं तेषां वयं स्वागतं कुर्मः। पुनः अद्य गवेषिका पुनश्च आचार्या सुश्री सस्मिता पतिमहाभागा वर्तते मुख्य आलोचिका तस्याः स्वागतं कुर्मः। सुश्री पति सस्मिता जा लोचिका मुख्यतोद्यनः तस्या सुस्वागतं कुर्वे। श्री सदाशिव चिंतने वयं तस्याः स्वागतं कुर्मः जा भवति मुख्य आलोचिका। पुनश्च अस्माकं अत्र प्रशांत कुमार महोदयाः जे संयोजकाः सन्ति शान्तचित्ता स्थिरधियो जे सभा योजने रताः श्री प्रशांत कुमाराणां तेषां सुस्वागतं मुदा सर्वेषां स्वागतं अस्माभिः कृतं। पुनश्च बुद्धेश्वर समेतानां सर्वेषां सहयोगिनां सादरं स्वागतं कुर्वे। व्यासश्री ज्ञानमण्डपे वयं सर्वेषां स्वागतं कुर्मः। परन्तु एतदेव वयं जानीमः यदि भवादृशाः विद्वत् प्रवराः अत्र सम्मिलिताः न स्युः तदा इदं अनुष्ठानं कीदृशं वा स्यात्। तदर्थं किं कर्तव्यं तदर्थं इदं एव कर्तव्यं यत् एवं भूतस्य ज्ञान प्रकरस्य उपस्थापनाय भवादृशानां विद्वत् प्रवराणां वयं स्वागतं कुर्मः। जेषां प्रज्ञाधनानां समुपस्थितिरहो सर्वसौख्य प्रदास्ते जेषां स्थित्याद्यवक्त्री निज हृदय तटे मोदमत्यन्तमेति जेषां संयोग जोगात् भवति मधुमयी भावभुविर्मनोज्ञा तेषां विद्याधराणां सहृदय सुहृदां स्वागतं नः। सर्वेषां वयं स्वागतं सुस्वागतं व्याहरामः। पवित्र हृदयानां प्रहराज महाभागानां गवेषणा विषयम् आधारीकृत्य सर्वेषां चेतः समुत्कण्ठते। अतः तदर्थं सर्वेषां स्वागतं सुस्वागतं विज्ञाप्य विरमामि विस्तरात्। जयतु भारतं जयतु संस्कृतम्। वयं धन्याः कृतकृत्याः आचार्याः भवताम् एतादृशी उपस्थापना अस्माकम् अत्र ये सर्वे गवेषकाः सन्ति मार्गनिर्देशकाः सन्ति तेषां कृते अवश्यमेव प्रेरणादायी भविष्यति इत्यत्र नास्ति सन्देहस्य लेशः। इति हेतुः पुनरेकवारं व्यासश्री परिवार पक्षतः भवतां साधुवादं कृतज्ञतां विनिवेदयामि। भवन्तः जानन्ति सर्वे अस्माकं सभापतयः आचार्याः हरेकृष्ण शतपथि महोदया अस्माभिः सह संयोजिताः सन्ति जेषाम् आशीर्वचनं वयं शिरसा निधाय
अग्रे गच्छामः। अपि च अस्य कार्यक्रमस्य किं उद्देश्यं किं रहस्यम् अद्य एकं नूतनं विषयः अस्ति। धर्मशास्त्रविषये अद्य अस्माकम् आलोचना भविष्यति। इति हेतोः ते आचार्याः कार्यक्रमस्य बीजं कार्यक्रमस्य उद्देश्यं रहस्यम् इत्यादिकं प्रतिपाद्य अस्माकं समेषां कृते आशीर्वचनं दास्यन्ति। इति हेतोः आचार्य अनुरुध्यन्ते कृपया भवताम् आशीर्वचनम् अस्माभिः कृते प्रयच्छन्तु इति अस्माकं कृते प्रयच्छन्ति इति आचार्याः। व्यासश्री परिवारस्य सर्वेभ्यः सदस्येभ्यः नमो नमः। सर्वेषां च हार्दं स्वागतं सुस्वागतम् अभिनन्दनं शुभाभिनन्दनं। भवद्भिः सम्प्रति श्रुतं प्रमोदमिश्रपादानां मोदः श्लोकत्वमागतः। वाल्मीकेः कदाचित् शोकः श्लोकत्वमागतः, किन्तु आधुनिक वाल्मीकेः प्रमोदमिश्रपादानां मोदः आनन्दः एव श्लोकत्वमागतः। सः अस्माकम् उपदेष्टा मार्गदर्शकः सर्वदा अस्माकं कार्यक्रमेषु अयं कार्यक्रमः तेषामेव कार्यक्रमः। सर्वदा ते मोदान्विताः आनन्दान्विताः। साहित्यस्य काव्यस्य शास्त्राणां भारतीय संस्कृतेः तदेव लक्ष्यं। सद्यपरनिर्वृत्तये कान्ता संमिततया उपदेशदुजे सद्यपरनिर्वृत्तये समनन्तरमेव रसास्वादनामिति। एवं भवन्तः सर्वे जानन्ति आनन्द निस्यन्दिषु रूपकेषु भवतु। अद्य अस्माकं परमं सौभाग्यं यत् जं विषयम् आधारीकृत्य आलोचनाचक्रम् अनुष्ठीयते सः विषयः अतीव गुरुत्वपूर्णः। अस्माकं सर्वेषां गुरवः सर्वेषां पूज्याः वन्दनीयाः भवन्ति प्रोफेसर सदाशिव प्रहराज महोदयाः। ते बहुषु महाविद्यालयेषु विश्वविद्यालयेषु कार्यं कृत्वा यशः अर्जितवन्तः। न केवलं यशः, यशसे अर्थकृते व्यवहार विदे शिवेतरक्षतये सत्यपरनिर्वृत्तये यशः अर्जितवन्तः, व्यवहारं प्रदर्शितवन्तः, साधु व्यवहारं प्रदर्शितवन्तः। भवन्तः जानन्ति बहवः संस्कृतज्ञाः सन्ति, तेषां केवलम् उच्चारणे संस्कृतम्, किन्तु सदाशिव प्रहराज महोदयाः ते तु उच्चारणे संस्कृताः आचरणे अपि संस्कृताः। ते विचारणे संस्कृताः प्रसारणे अपि संस्कृताः। सर्वत्र तेषां शारीरिक संस्कृतं मानसिकं संस्कृतं आत्मिकं संस्कृतं त्रिविधं संस्कृतं तेषां सविते विद्यते। केचन वयं भवामः केवलं कदाचित् शारीरिकं, केषाञ्चित् मानसिकं, केषाञ्चित् केवलम् आध्यात्मिकं वा आत्मिकं संस्कृतं, किन्तु तेषां त्रिविधम् एव संस्कृतम्। अद्य प्रोफेसर आचार्य सदाशिव प्रहराज महोदयानां कृतिषु गवेषणाधारा प्रसंगेऽस्मिन् केवलम् एतत् उल्लेखनीयं भवति यत् सम्प्रति ये कवयः विद्यन्ते, शास्त्रकाराः सन्ति, रचनाकाराः विद्यन्ते, लिखन्तः सन्ति, किमपि काव्यानि रचयन्तः सन्ति, शोध प्रबन्धान् अपि विरचयन्तः विभान्ति। तत्र ते यदा किमपि शोधकार्यं कुर्वन्ति ते किं कुर्वन्ति न यथा तेषां शोधकार्याणां निष्कर्षस्य साम्प्रतिक समाजे प्रासंगिकता भविष्यति तदर्थं ते यत्नवन्तः भवन्ति। नो चेत् तेषां शोधस्य किमपि कोऽपि अर्थः नैव भविष्यति। ये भवन्ति, ये काव्यानि अपि लिखन्ति, समसामयिक समाजस्य प्रभावः तेषाम् उपरि पतति। अतः यदि तेषां काव्यानाम् उपरि, शास्त्राणाम् उपरि, प्रबन्धानाम् उपरि गवेषणा क्रियते, अधिकतया एव समाजः उपकृतः भवति। एतदर्थं व्यासश्री परिवार पक्षतः समग्र मानव समाजस्य उन्नतये मंगलार्थं
अस्माभिः अयमेव अभिनव कार्यक्रमः एव प्रारब्धः। अस्मिन् कार्यक्रमे अहम् आनन्दितः यत् बहवः एव अस्माकं जनाः परिवारस्य एव जनाः संस्कृतस्य एव जनाः सम्पृक्ताः भवन्ति। न केवलं भारतवर्षस्य विद्वांसः, भारतात् बहिः अपि अनेके विद्वांसः अत्र सम्पृक्ताः भवन्ति। एतत् सर्वं लिपिबद्धं भवति युगं युगं यावत्। अतः अद्य यः विषयः अस्माभिः निर्धारितः आचार्य सदाशिव प्रहराज महोदयानां कृतिषु गवेषणाधारा, इतः पूर्वं सूचना एव प्रदत्ता। राष्ट्रपति सम्मान प्राप्ताः सदाशिव प्रहराज महोदयाः काव्यानि अपि लिखितवन्तः, शास्त्राणि अपि विरचितवन्तः, शोध प्रबन्धान् अपि विरचितवन्तः। शोध प्रबन्धाः विशेषतः धर्मशास्त्रम् आधारीकृत्य एव नित्य नूतनाः शोध प्रबन्धाः, येषां शोध प्रबन्धानां कश्चन सन्देशः एव समाजस्य कृते, समाजस्य उपकाराय, समाजस्य लाभाय एव विद्यते। भारतीय संस्कृतेः संरक्षणार्थम् अस्माकम् अध्ययन अध्यापन परम्परायाः या महनीया संस्कृति विद्यते, तस्याः संस्कृतेः परिवर्तनार्थं, परिरक्षणार्थं, परिभृङ्गणार्थम् आचार्य सदाशिव प्रहराज महोदयैः महान् प्रयत्नः कृतः। एतदर्थम् अस्माभिः दृष्टं तैव भवन्ति अस्माकं सर्वेषां प्रियतमाः आचार्याः, ये बहूनि वर्षाणि यावत् जत्र जत्र अखिल भारतीय प्राच्य विद्या सम्मेलनस्य अनुष्ठानं भवति तत्र तत्र गत्वा स्वकीय गवेषणायाः यः निष्कर्षः, तस्य निष्कर्षस्य एव लिपिबद्धं कृत्वा एकस्मिन् क्षुद्र प्रबन्धे सर्वेषां मध्ये ते बण्टनं कृतवन्तः, प्रचारं कृतवन्तः। मया उक्तं न केवलम् आचरणे, न केवलम् उच्चारणे, अपि तु विचारणे, प्रचारणे अपि ते संस्कृताः। तेषाम् अनुसन्धानं तेषां रक्ते एव सन्निहितं विद्यते। सर्वदा ते चिन्तयन्ति किमपि नूतनं तथ्यमेव आविष्कर्तुं, येन नूतनेन तथ्येन समाजस्य महान् उपकारः भविष्यति, अस्माकं परम्परा एव सुरक्षिता भविष्यति। ते तु पारम्परिकाचार्याः भवन्ति, महान्तः एव विद्वांसः भवतु। तैः जानि जानि काव्यानि विरचितानि, तानि तु अतीव उत्कृष्टानि। आध्यात्मिक विषयम् आधारीकृत्य विशेषतः तेषां कविताः एव प्रवर्तन्ते। भगवत्याः अथवा भगवतः स्तुतिपरकं काव्यं तदेव अतीव उत्कृष्टं काव्यम् इति अहं चिन्तयामि। मयूरशतकं यथा भगवतः सूर्यस्य आराधनार्थं मयूरकविना एव विरचितं तत् काव्यम् अद्यापि जीवितम् अस्ति। नास्ति तेषां जसक्काये जरा मरणजं भयम्। ते तु सुकृतिनः एव कवयः, रससिद्धा कवीश्वराः। तत्र यः रसः सः अद्भुतरसः, सः एव अलौकिकः रसः, सः एव रसो वै सः। रसंहेवायं लब्ध्वा आनन्दी भवति जनः, यथा तैत्तरीय उपनिषदि एव उक्तम्। अतः भवतु तेषां काव्यस्य एव अंतर्निहित धारा भवति आध्यात्मिकी शक्ति। अतः तत् काव्यं तादृश काव्यानाम् आवश्यकता विद्यते। धर्मशास्त्रं जीवनस्य दर्पण सदृशं मार्गदर्शकं भवति। धर्मः एव न केवलं मानव जीवनम् अपि तु विश्वं समग्रं ब्रह्माण्डम् एव नियन्त्रयति, धारयति इति धर्मः। अतः विद्वद्भिः सेवितः सद्भिः नित्यम् अद्वेषरागिभिः।
ये अयमेव धर्मः, जो धर्मः तं निबोधत। अतः एतादृशः ज धर्मः सः धर्मः न केवलं तेन प्रचारितः न केवलम् आचरितः अपितु तादृशस्य धर्मस्य उपरि तेन अनुसन्धानम् अपि कृतम्। तद अनुसन्धानम् आधारीकृत्य अद्य जा उपस्थापिका आधार पुरुष रूपेण वर्तमाना अस्माकं विदुषी कल्याण्या उपस्थापनं करिष्यति सा भवति अस्माकं सर्वेषाम् आदरणीया कन्या सुश्री सुस्मिता एव। गंगाधर मेहर महाविद्यालय विश्वविद्यालय अध्यापिका रूपेण कार्यं करोति और सर्वथा उदीयमाना एव। क्रमशः बहु प्रयत्नं करोति संस्कृत साहित्ये यत् तत्त्वम् अस्ति तेषां तत्त्वानाम् आविष्करणार्थं गवेषणात्मकः मनोभावः एव तस्या विद्यते। अतः बुद्धेश्वर षडङ्गी महोदयः धन्यवादार्हः, प्रशांत महला महोदयः धन्यवादार्हः। एतादृशः आधारपुरुषाः अस्माभिः सर्वदा एव निमन्त्र्यन्ते, येषां गवेषणा स्वकीय गवेषणाधारायां किमपि नावीन्यं किमपि प्रावीण्यम् एव अस्माभिः दृश्यते, दरीदृश्यते, न केवलं दृश्यते, बारम्बारम् एव दृश्यते। अतः सुस्मितायाः कृते परिवारस्य पक्षतः पुनरेकवारम् अभिनन्दनं, शुभाभिनन्दनं, स्वागतं सुस्वागतं। भगवत्याः करुणया सा अग्रे गच्छतु। व्यासश्री परिवारः एव व्यासश्री परिवार पक्षतः आयोजितम् इदं ज्ञानमण्डपं भवति उपयुक्त वेदिका उदीयमानानां विदुषां विदुषीणां कृते एव। ये व्यासमण्डपेन सार्धं व्यास ज्ञानमण्डपेन सार्धं ये संयुक्ताः भवन्ति तेषां भावधारा भिन्ना भवति। कुतः अस्माकं संस्कृतिः एव स्वतन्त्रा भवति। जा संस्कृतिः व्यासस्य संस्कृतिम् आधारीकृत्य एव प्रवर्तते। व्यासः भवति अचतुर्वदनो ब्रह्मा द्विबाहुरपरो हरि अभाललोचनः शम्भोर्भगवान् बादरायणः। सः बादरायणः व्यासः, सः एव ब्रह्मा, स एव विष्णु, स एव भवति अभाललोचनः शम्भुः महेश्वरः। तेन किं कृतं? तेन कृतं महत् कार्यं कृतं। न केवलं पुराणानां रचयिता, 18 पुराणानां कर्ता सत्यवती सुत, न केवलं महाभारतस्य रचयिता, न केवलं ब्रह्मसूत्रस्य प्रणेता, न केवलं वेदस्य संकलयिता, अपितु ते भवन्ति नमोस्तुते व्यास विशाल बुद्धे फुल्लारविन्दाय तपत्र नेत्र येन त्वया भारत तैल पूर्ण प्रज्वालित ज्ञानमय प्रदीपः भवद्भिः ज्ञानमय प्रदीपः एव विश्व समक्षं प्रज्वालितः। येन ज्ञानमय प्रदीपेन समग्रं विश्वम् एकदा ज्ञानालोकेन आलोकितम् उद्भासितमासीत्। तस्मिन्नेव समये इदं भारतवर्षं विश्वगुरुरूपेण विवेचितम् आसीत्। सुहृदः, सम्प्रति एतादृशः ज्ञानमय प्रदीपः क्रमशः क्षीयते, क्रमशः एव क्षीणः भवति, आलोकः क्षीणः भवति। अतः भारतवर्षं विश्वगुरुपदव्याः दूरे एव वर्तते। यावत् पर्यन्तं ज्ञानमय प्रदीपस्य पुनः प्रज्वालनं न भवति तावत् पर्यन्तं भारतवर्षस्य कृते या विश्वगुरु मर्यादा अस्माभिः प्रार्थ्यते काम्यते तादृशी विश्वगुरु मर्यादा अस्माभिः न प्राप्स्यते। आगच्छन्तु सर्वे। क्षीयमाणः सः प्रदीपः सम्प्रति अस्माभिः पुनरेकवारं मिलित्वा एव प्रज्वाल्यते, प्रज्वालयिष्यते। येन व्यासः भवति ज्ञानस्य मूर्तिः, शम्भोः मूर्तिः, सः विज्ञानस्य मूर्तिः। अतः व्यासश्री परिवारः एकः भवति मण्डपः,
प्लाट्फॉर्म जत्र सस्मिता सदृशाः बहवः आधारपुरुषाः अत्र आगत्य स्वकीय प्रतिभां प्रदर्शयन्ति। पुनरेकवारं धन्यवादः। जे मम सुहृदः छात्राः अनुसन्धातारः अध्यापकाः कुलपतयः पूर्वकुलपतयः भावी कुलपतयः, अहं तु सर्वदा कथयामि, यदि एकस्मिन् संस्कृत सदस्य एकस्यां संस्कृत सभायां कश्चन संबोधनं कुर्यात् तर्हि केवलं संबोधनत्रयमेव यथेष्टम्। कुलपतयः पूर्वकुलपतयः भावी कुलपतयः सर्वे भवन्ति भावी कुलपतयः। अतः भवतु अस्माकं सर्वेषां कृते शुभेच्छा विद्यते। सर्वेभ्यः नमो नमः। प्रवीणानां कृते सर्वदा अभिनन्दनं कृतज्ञता ज्ञापनं क्रियते। विनम्रम् एव कार्तज्ञं विनिवेद्यते। तरुणानां कृते अनुसन्धातॄणां कृते वयमेव मार्गदर्शकाः आशीर्वादप्रदायकाः। तेषां कृते सततम् अस्माकं शुभेच्छा विद्यते। ते अग्रे गच्छन्तु, वयं तु पश्चात् भागे स्थित्वा तेषाम् अग्रगतिं दृष्ट्वा आनन्दिताः भविष्यामः। यः आनन्दः पुनरेकवारं स्मारयितुम् इच्छामि। प्रमोदमिश्र महोदयेन अभिव्यक्तः प्रमोदमिश्रपादानां बोधः श्लोकत्वमागतः। महला महोदयेन उक्तं किमर्थं श्लोकाकारेण ते कथयन्ति? न तस्मिन् समये एव श्लोकाकारेण एकः जनः कथयितुं प्रभवति यस्मिन् समये तस्य कश्चन आन्तरः भावः प्रबलः भवति। अतः आन्तरः भावः प्रमोदमिश्र महोदयानां भवति। मोदः आनन्दः प्रबोधः साक्षात् स एव श्लोकत्वम् आगतः। सर्वेभ्यः पुनरेकवारं धन्यवादाः। अयं कार्यक्रमः सर्वेषां कृते मङ्गलदायकः भवतु इति प्रार्थयित्वा पुनरेकवारं भवद्भ्यः सर्वेभ्यः मम शुभेच्छां शुभाकाङ्क्षां विनिवेद्य विरमामि। धन्यवादाः। नमस्कारः। वयं धन्याः कृतकृत्याः भवतां चरणकमलयोः कोटिशः प्रणामाः विनिवेद्यन्ते अस्माकं व्यासश्री परिवारपक्षतः। यथा भवन्तः उक्तवन्तः अस्माकं भाषायां केवलं संस्कृतं न तिष्ठतु, अस्माकं चिन्तनं भावनं कार्यं पठनं सर्वं संस्कृतमयं भवतु इति यथा अत्र भवन्तः उक्तवन्तः। भवतां इयं वाणी अस्माकं समेषां छात्राणां कृते, शोधकर्तॄणां कृते, गवेषकानां कृते, मार्गनिर्देशकानां कृते प्रेरणादायी भविष्यति इति हेतु भवतां पुनः एकवारं साधुवादं कृतज्ञतां विनिवेदयामि। प्रकृतम् इदानीं वयम् अनुसरामः। भवन्तः जानन्ति अद्य अस्माकम् आलोच्य विषयः वर्तते आचार्य सदाशिव प्रहराज कृतिषु गवेषणाधारा। विषयम् उपस्थापयितुम् अत्र अस्माभिः सह याः सन्नद्धाः सन्ति, संयुक्ताः सन्ति ताः भवन्ति सम्बलपुरे अवस्थितस्य गंगाधर मेहर विश्वविद्यालयस्य संस्कृत विभागस्य असिस्टेंट प्रोफेसर रूपेण कार्य कुर्वन्ति सुश्री सस्मितापति महोदया। इदानीं ताः महोदयाः अनुरुध्यन्ते भवत्यः कृपया भवतीनां विषयम् उपस्थापयन्तु इति। नमः सभाये उपस्थितेभ्यः सर्वेभ्यो मम गुरुवर्येभ्यो नमो नमः। मम सौभाग्यम् इदानीं तु व्यासश्री परिवार पक्षतः अद्य बहु गवेषणा धारा मध्ये अवस्थिताः छात्राणां कृते एकं विषयं तु उपस्थापयितुं मया तु सम्भवति इति एकं सुयोग्यम् अपि दातुं शक्यते इति मम सौभाग्यं वर्तते। अत्र भवत्यां सम्मुखे प्रोफेसर सदाशिव प्रहराज पादानां कृतिषु गवेषणाधारा इति विषयम् अवलम्ब्य मया अद्य चर्चासत्रे यत्किञ्चिदपि मया शक्त्यानुसारं
मम ज्ञानानुसारं तु आलोचना क्रियते। अनुसन्धानस्य प्रारम्भविषये वयं सर्वे जानीमः, संस्कृतकाव्यसाहित्ये अनुसन्धानस्य प्रवाहधारा बहुकालात् अपि चलति प्रवर्तते, अद्यापि प्रवर्तते। तन्मध्ये तु वयं सर्वे जानीमः, शोधकार्यस्य प्रमुखप्रयोजनो मध्येषु गुरुत्वपूर्णतथ्यानि भवन्ति, गुरुत्वपूर्णं प्रयोजनानि भवन्ति इति सत्यतथ्यस्य उद्घाटनं कृत्वा भ्रमात्मकतथ्यानां निराकरणं तथा मानवकल्याणाय, समाजकल्याणाय, समाजपरिष्करणाय नूतनतथ्यानाम् उपस्थापनम्। नूतनतथ्यानाम् उपस्थापनम्, आविष्करणम् इतोपि संस्कृतकाव्यसाहित्यस्य साम्प्रतिकयुगे एक प्रमुख लक्ष्यरूपेण शोधछात्राणां कृते एकं प्रयोजनरूपेण उपस्थाप्यते। तदर्थम् अस्माकं सम्मुखे प्रोफेसर सदाशिव प्रहराजपादानां महोदयानां कृतिषु इतोपि ये छात्राणां तु तेषां कृतीनां विषये न जानन्ति, वा इतोपि जानन्ति तु परन्तु सम्यक् रूपेण न जानन्ति, तेषां कृते इदं सत्रं तु बहु सम्यक् भविष्यति इति अस्माकं अनुमानं भवति। भारतीय संस्कृति विचारधारायाः यदि उत्कर्षता, यदि प्रचार प्रसारार्थं कोऽपि छात्रः, गवेषकः तु इच्छा ज्ञानस्य इच्छा करोति इति, तदर्थं काव्यशास्त्राणाम् अध्ययनं निश्चितरूपेण आवश्यकं, काव्यशास्त्राणां ज्ञानम् आवश्यकम् अस्ति। अस्माकं काव्यशास्त्रस्य संख्यापि बहु वर्तते, नाटकादिषु वर्तते, स्तोत्रकाव्यादिषु वर्तते, महाकाव्यादिषु वर्तते। एतेषु ग्रन्थेषु बहवः शोधकार्याणि इदानीमपि चलति, अतीतेऽपि कृतमासीत्, भविष्यत्कालेऽपि अवश्यं भविष्यति। बहु प्रसिद्धः प्रोफेसर सदाशिव प्रहराज महोदयस्य कृतिषु स्तोत्रकाव्यानां, भक्तिकाव्यानां रचना बहुधा उपलभ्यते। रचना माध्यमेन आधुनिक संस्कृत काव्य साहित्ये तस्य एक स्वतंत्र स्थानं वर्तते। इदानीं सदाशिव प्रहराज महोदयस्य न केवलं काव्य साहित्ये अपरन्तु शिक्षा क्षेत्रे अपि बहु अवदानं परिलक्ष्यते। एतदर्थं प्रथमं मया तस्य परिचयम् अत्र दातव्यम्। प्रोफेसर सदाशिव महाभागः ओडिसा प्रदेशस्य नयागढ़ मण्डले लतार नामक ग्रामे 1937 तमे वर्षे अगस्त मासस्य 24 दिवसे श्री भागवत प्रहराजस्य तथा श्रीमत्याः चन्द्रमणि देव्याश्च कनिष्ठपुत्र रूपेण अजायत। तस्य बहु स्वभावः तु बाल्यादपि ज्ञायते। श्री सदाशिव प्रहराज महाभागः विविध शास्त्रेषु सुपण्डितः, अतीव सरलः, विनम्रः, अतिथिपरायणः, सदाचार संपन्नः, आदर्शनिष्ठश्च भवति।
तस्या पत्नी भवति पार्वती देवी तापि विदुषी अनुपमा व्यक्तित्व संपन्ना सुशीला मधुरभाषणी च भवति। महोदयस्य ज्येष्ठ भ्राता भवति एकं तु तस्य नाम भवति श्री गोविंद प्रहराजः। महाभागस्य तिस्रः कन्या भवन्ति शान्तिप्रिया धर्मप्रिया नीतिप्रिया तथा पुत्रद्वयमपि वर्तन्ते। पुरुषोत्तमः नरोत्तमः इति पुत्राः अपि तस्य एते पुत्राः सन्ति। सः तु दर्शनशास्त्रे धर्मशास्त्रे स्वस्य स्नातकोत्तर शिक्षा तथा विद्यावारिधि प्राप्तवान्। तस्य कार्यकालस्य कर्मस्थानस्य प्रारम्भं तु उत्कल विश्वविद्यालये रिसर्च असिस्टेंट रूपेण प्रारभ्यते तथा तस्य कर्मस्थान रूपेण समग्र उत्कल प्रदेशे पूरी मध्ये संबलपुर मध्ये याजपुर मध्ये भद्रके यत्र कुत्रापि महाप्रसिद्ध विद्यालये महाविद्यालयेषु तत्र तस्य कर्मस्थानं तु कर्मस्थाने सः अवस्थापितवान्। सः प्राध्यापक रूपेण गंगाधर मेहर विश्वविद्यालयतः तस्य कार्यावसानं तु लब्धवान् तु सः कार्यावसानं लब्धवान्। तस्य काव्यकृतय विषये तु अस्माकं चर्चा अत्र दीयते, संक्षिप्त रूपेण दीयते। सर्वस्वम् इति काव्यं तु तेन लिखितमस्ति। अस्य उत्कल भाषायामपि अनुवादः लभ्यते इदानीं। श्रीदेवी भागवत दर्पणः, स्तुतिमालिका, श्रीदेवी महात्म्यं, संक्षिप्त श्रीराम श्रीकृष्ण चरितम, भुवनेश्वरी चरितम, श्री राधा कृष्ण चरितम, श्लोक रत्नावली, श्री राधा कृष्ण स्तुतिमाला, स्तुति रत्नावली, श्री राम श्लोक रत्नावली, संक्षिप्त रामायणावली इत्यादि स्तुति ग्रंथान् विरच्य सः तु आधुनिक संस्कृत काव्येषु उत्कल मंडले समग्र भारत मंडले तु प्रसिद्धिः लब्धवान् सः। तस्य कृतिषु मध्ये यत्किञ्चित् कृतीनां विषये अपि अद्य आलोचनं कुर्मः। श्री भुवनेश्वरी चरितमिति ग्रन्थ तेन लिखितमस्ति। इदं चरितं ग्रन्थं तु श्रीदेवी भागवत महापुराणस्य उपरि विरचितमस्ति। श्रीदेवी भागवत महापुराणस्य महात्म्यं श्री स्कंदपुराणे मानसखण्डे 5 अध्यायेषु विस्तररूपेण लिखितमस्ति। श्रीदेवी भागवत महापुराणस्य महत्त्वम् अस्माकं भुवनेश्वर प्रदेशे सर्वाधिक प्रामाणिक रूपेण ग्रहणं क्रियते। श्रीदेवी भागवत महापुराणेषु 18 पुराणेषु सर्वश्रेष्ठत्वं सूचयति। अनेक महर्षि अनेक पुराणेषु अस्य प्रसिद्धिः अस्ति इति ज्ञायते। तत्र तु श्रीदेवी भागवत महापुराणस्य आलोचिते तृतीय स्कन्धे 30 अध्यायेषु सम्मिलिताः मध्ये श्री सदाशिव प्रहराज विरचितं श्री भुवनेश्वरी चरितमिति ग्रन्थस्य उद्धृतः श्लोकः अत्र लभ्यते। श्लोकः अत्र विरचितमस्ति। अत्र श्री भुवनेश्वरी चरितं ग्रन्थे तु श्री भुवनेश्वरी आद्या देवी आदिमाता इति विषयं तु लिखितमस्ति। तथा तु महाराज जनकस्य उपदेश प्राप्ते सुखदेवस्य मिथिलागमनं, महापुराण उपदेशः, श्री वासुदेवस्य जन्मादि वर्णनं, व्यासदेवात् पुत्र
योत्पत्ति पाण्डवानां जन्म श्री भुवनेश्वरी वर्णनम श्री हरिणा श्री ब्रह्मणा श्री शिवेन च कृता श्री देवी स्तुति वर्णनम श्री नवरात्र विधि वर्णनम श्री रामचंद्रेण कृतं देवी पूजनम वर प्राप्तिः रावणस्य वध विषये अपि अत्र आलोचितम् अस्ति। तन्मध्ये श्रीकृष्ण जन्म प्रसंगः अपि लभ्यते। इन्द्रेण स्वकन्याया जयन्त्याः श्री शुक्राचार्य सेवार्थं प्रेषणमिति विषयं नरनारायणभ्यः सह प्रह्लादस्य युद्ध विषयेपि अत्र आलोचनं वर्तते। अस्मिन् चरितग्रन्थे तु 30 अध्यायाः सन्ति। बहु सुन्दररूपेण अत्र तु ज्ञानवर्धकतया सारस्वतवाणी आलोचनतया अत्र श्री सदाशिव प्रहराज महोदयेन वर्णना देवी श्रीदेवी महात्म्यं तु श्रीदेवी चरितं तु बहुधा आलोच्यते अत्र। पुनश्च सात्विक राजस तामस यज्ञादीनां वर्णनं राजसूय यज्ञस्य वर्णनम् इत्यादि विषये अपि सः बहु सुन्दरं लिखति इति मुनीनां सात्विकं प्रोक्तं नृपाणां राजसं स्मृतं तामसं राक्षसानां वै ज्ञानिनां तु गुणिज्ञतम्। अत्र तु मानस राजस सात्विक मानस यज्ञस्य अर्थात सात्विक राजसिक तामसिक यज्ञस्य वर्णना तस्य महिमा श्री व्यासदेवस्य जन्मेजयं प्रति किं प्रकारकम् उपदेशः भवति इति अत्र वर्णितमस्ति। तत्परम् अन्य एक ग्रन्थ अपि तेन लिखितमस्ति भक्त सर्वस्वम्। संस्कृत भाषाया तु बहूनि स्तोत्राणि लभ्यन्ते। बहुविध संस्कृत स्तोत्राणां पूर्णांग विशुद्ध रूपं श्री सदाशिव प्रहराजैः स्वमातृभाषाया कृतम्। न केवलं संस्कृत भाषायाः उन्नत्यर्थं सः कार्यं करोति अत्र, अपरं तु ओडिया उत्कल भाषाया अपि तस्य विशुद्धीकरणं प्रगत्यर्थं सः अपि चेष्टितः आसन्। श्री सदाशिव प्रहराजः भक्त सर्वस्वम् इति ग्रन्थमेकं विरचितवन्तः। तत्र देवतानां स्तुत्यर्थं मङ्गलाचरणे सः लिखितमस्ति सर्वविघ्न विनाशाय सर्वमङ्गल हेतवे पार्वती प्रियपुत्राय गणेशाय नमो नमः। अत्र गणेशं तत्परं परं ब्रह्मं विश्वजननीं श्री विष्णु रामचन्द्रम् इत्यादीनां श्री भगवान् देवी शारदां प्रणमन्ति। किमर्थं मङ्गलाचरणं तु ग्रन्थस्य विघ्न विनाशाय तु आवश्यकमस्ति इति अस्माकं काव्यशास्त्रीय धारा काव्यशास्त्रीय परंपरा। तदर्थं तु मङ्गलाचरणे तेन दत्तम् इदम्। भक्तः किं भवति, भक्तस्य स्वरूपम् अंतरात्मा मध्ये भक्ति महिमा कथं भवति, भगवान् कः, तत्र अनुसंधानं तत् जिज्ञासा विषये बहुविस्तरतया अत्र प्रोफेसर सदाशिव प्रहराज महोदयेन तु लिखितमस्ति। तत्स्वरूपं श्रीदेवी भागवत दर्पण इति ग्रन्थमपि तेन विरचितम्। 18 पुराणानां मध्ये अन्यतम श्रीदेवी भागवतं पुराणम् उपरि पुनर्वारम् एकम् अन्यं ग्रन्थं रचितम् इति श्री भागवत दर्पण ग्रन्थे भागवत श्रीदेवी भागवत पुराणस्य काश्चन श्लोकाः अत्र उत्कल अनुवाद रूपेण नियोजितः। अस्य पुराणस्य महात्म्यं स्वयं व्यासदेवः राज्ञः जन्मजयं श्रावितवान् ग्रन्थस्मिन् क्रमानुसारं
देवी भुवनेश्वरी मधुकैटभश्च तेषां वध विषयादि श्री सदाशिव प्रहराज महोदयेन तु वर्ण्यते। श्री देवी भागवत दर्पणस्य आदौ भुवनेश्वरी श्री भुवनेश्वर तथा सर्वदेवानां स्तोत्रादि विषयं तु अतीव सरलतया अतीव ललिततया सुमधुर स्वरेण सुमधुर छन्देन तु प्रोफेसर सदाशिव प्रहराज महोदय तु विरचितवान्। अत्र शब्द संयोजना बहु सरलं भवति। तदुपरि संक्षिप्तं श्रीराम श्रीकृष्ण चरितम् अस्ति। अस्मिन् ग्रन्थे आलोच्य विषयाः भवन्ति रामायणस्य विषयाः। महोदयैः रामायणे विरचित विषयाणां वाक्यांशं स्वरचित श्री संक्षिप्त श्रीराम श्रीकृष्ण चरितम् ग्रन्थे श्लोकान्तरे चर्चा कृता। अस्मिन् ग्रन्थे रामायणं तथा श्रीकृष्णस्य चरितम् उभयानां चरितम् उभयोः चरितम् अत्र तु चर्चा लभ्यते। पुराकाले यदा वयं सर्वे जानीमः महर्षि वाल्मीकि नारदस्यैव रामायणं श्रुत्वा भक्त्या भावाविष्ट हृदये स्नानार्थं गतः। तस्मिन् क्षणे एकेन व्याधेन क्रौञ्च विद्धं दृष्ट्वा मुनिः क्रुद्धः अभवत्। स्वमुखात् श्लोकात्मकं श्लोकमेकम् अब्रवीत्, यथा मा निषाद प्रतिष्ठां त्वमागमः शाश्वतीः समाः। तस्मिन् काले ब्रह्मास्तत्र समागत्य वाल्मीकिं वरयाचनं कृतं। ते कथयन्ति, मम वरेण रामस्य निखिलं चरितं भवान् रचनां कुरु। यः ग्रन्थः इति रामायण रूपेण ख्यातं रामस्य चरितम् अस्मिन् ग्रन्थ माध्यमेन समग्र विश्वे तु प्रतिष्ठापितः आसन्। इदं रामायणे रामचरिते भक्तिं प्रदर्श्य श्री सदाशिव प्रहराजः संक्षिप्त श्रीराम श्रीकृष्ण चरितमिति ग्रन्थः तु रचितवान्। तत्र तु सम्पूर्ण रामायण सप्तकाण्डैः वर्णितं विषयाणां तु संक्षिप्तीकरणम् अत्र ग्रन्थेषु उपलब्धाः भवन्ति। रामादीनां जन्मः, तेषाम् उपनयनं, बाल्यक्रीडां, गुरुकुल प्रतिगमनं, सीता विवाहं, वनवासं, रावणस्य वधम् इत्यादिकं विषयं तु अत्र श्रीराम चरिते पूर्वार्धे तु सम्यक्तया वर्णितमस्ति। ग्रन्थस्य उत्तरार्धे यथा तु संक्षिप्त कृष्णचरितमस्ति, तत्र गुरुकुले विद्यासमाप्तिः, मथुरायाः द्वारकां प्रति गमनं, श्रीकृष्णस्य कालयवनवधः, मुचकुन्द इति ऋषय मुनेः तपस्यार्थं गमनं, ऋणत्यागी कृष्णचन्द्रः, श्री बलराम श्रीकृष्णचन्द्रयोः पराक्रमः, श्री कृष्णकृत पौण्ड्रकवधः, श्री बलरामकृत द्विविधवधः, भीमसेनकृत जरासन्धवधः, युधिष्ठिरकृत राजसूय यज्ञयोजनं, श्रीकृष्णेन कृतं शिशुपालवधः, शाल्ववधः, भीमसेन द्रौपद्यश्च दुर्योधनं प्रति उपहासः, द्यूतक्रीडा, बालसखा सुदामा उपाख्यानं, श्रीकृष्णस्य कौरव पाण्डवानां युद्धे दूतकार्यं, तस्य सहायता, श्रीकृष्णस्य सहायेन युद्धे पाण्डवानां विजयः, युद्धात् परम् अश्वत्थामावध,
श्रीकृष्णस्य गोलके प्रस्थानं श्रीकृष्ण चरितपाठस्य उत्तरार्धं तु श्री सदाशिव प्रहराज महोदयेन बहु सुन्दरतया वर्णितम् अस्ति। अत्र अस्मिन् संक्षिप्त चरितग्रन्थे श्रीराम श्रीकृष्णयोः सम्पूर्ण चरितं जन्मादारभ्य तेषाम् अवसानपर्यन्तम् इत्यादिकं विषयं तु बहुधा बहु सुन्दर श्लोकतया तु वर्णितमस्ति। स्तोत्रग्रन्थस्य प्रामुख्यं तु श्री सदाशिव प्रहराज महोदयस्य कृतीनां मध्ये परिदृश्यते। परवर्ती ग्रन्थं तु भवति स्तुतिमालिका। ग्रन्थेऽस्मिन् श्रीदेवीनां च देवानां स्तुतिः प्रोफेसर सदाशिव प्रहराजैः सज्जिता अस्ति। अत्र ग्रन्थेऽस्मिन् महोदयः आदौ सर्वरूपमयी आदिमाता देवीं नमस्करोति, यथा सर्वरूपमयी माता सर्वं मातृमयं जगत् अतोऽहं सर्वरूपां तां नमामि भुवनेश्वरीं। भुवनेश्वरी देवीं प्रति तस्य समर्पणत्वं तु अस्माकं बहुधा लक्ष्यते। अत्रापि मंगलाचरणरूपेण ग्रन्थस्य आदौ भुवनेश्वरीं प्रति तस्य नमस्कारं कृत्वा मंगलाचरणं दीयते। अत्र श्री भुवनेश्वरौ वन्दे देवान् देवीश्च सादरं विश्वानां दुःखनाशं तु कुर्वन्तु नित्यमङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् इति वेदस्य वाक्यं भवति, वेदस्य मन्त्रं भवति, उपनिषदानां मन्त्रं भवति तु जगत् कल्याणाय। तदोपरि तत्समम् अत्र ग्रन्थस्य विघ्न विनाशाय तथा समाज कल्याणाय तु मंगलाचरणं क्रियते श्रीदेवीं स्तुतिं कृत्वा। अत्र तदनन्तरं तु श्री गणेश नाम स्तुति, श्री गणेशस्य चरितमपि अत्र स्तुतिमालिका ग्रन्थे वर्णितमस्ति। रम्य मुखाय देवाय विद्या सिद्धि प्रदाय च विनाशकाय विघ्नानां गणेशाय नमो नमः। बहु सुन्दरं वर्तते। अत्र सृष्टेः आरभ्य श्रीदेव्याः या रूपं तस्या महिमा च वर्ण्यते। अस्मिन् संसारे सा विश्वव्यापी माता, सर्वेषां मंगलकारिणीं संतानकृते माता सद्य वात्सल्यरूपिणी इति प्रकाश्यार्थं सः लिखति। संतानानां कृते येयं सद्य वात्सल्यरूपिणी सर्वमंगलरूपां तां वन्दे श्री भुवनेश्वरीं। भुवनेश्वरी देवीं प्रति पुनर्वारं तु सः मन्त्रं महिमा तस्या महिमा अपि अत्र वर्ण्यन्ते। इदं प्रकारकम् अनेक स्तोत्र ग्रन्थ माध्यमेन रुद्राष्टकम्, अशोकाष्टकं, विष्णु सहस्रनाम, श्री हरिनाम इत्यादि देवानां देवीनां च स्तोत्रं ग्रन्थेषु विविध ग्रन्थेषु प्रोफेसर सदाशिव प्रहराज महोदयेन तु विस्तृततया सुन्दर शब्दतया तु वर्णितमस्ति। एकम् अनुसन्धानस्य अत्रापि दिगं लभ्यते। एकम् अनुसन्धानस्य सूत्रमपि लभ्यते। अत्र पुराण महाभारत रामायण ग्रन्थानां इत्यादि एतेषु ग्रन्थानां प्रभावः प्रोफेसर सदाशिव प्रहराज महाभागस्य कृतिषु सर्वदा लक्ष्यते। महाभारत रामायण पुराणादि तु ऐतिहासिक ग्रन्थाः इति धर्मशास्त्रेषु अथवा वेदेषु अपि प्रसिद्धाः।
तत्रापि सदाशिव प्रहराज महोदयेन यत् किञ्चिदपि व्याख्यानम् उपाख्यानं श्रीरामस्य अथवा श्रीकृष्णस्य अथवा देवीनां च स्तोत्रं रूपेण ऐतिहासिकग्रन्थे यथा महाभारतेषु लिखिता रचिता रामायणे लिखिता अथवा पुराणेषु उल्लिखिता विषयाणां बहु सुन्दरतया श्लोकरूपेण स्तोत्ररूपेण भक्तिभावेन वात्सल्यरूपेण समर्पणभावत्वरूपेण रचना लभ्यते। अत्र तेषां कृतिषु प्राबल्यं लभ्यते। एवमपि प्रमाणयितुं शक्यते सदाशिव प्रहराज महोदयस्य कृतिषु ऐतिहासिकग्रन्थानां प्राबल्यं लक्ष्यते। किमर्थं लभ्यते? संस्कृति परम्परायाः सम्मिलनार्थं प्रचारार्थं उज्जीवनार्थं सः जानन्ति अस्माकं संस्कृति परम्परा ऐतिहासिकग्रन्थेषु एव वर्तते, वेदेषु एव वर्तते, स्तोत्रग्रन्थेषु एव विद्यते, काव्येषु वर्तते। तदर्थं तेन रचितम् अत्र ग्रन्थेषु विषयवस्तु इति ऐतिहासिकग्रन्थानाम् आधारीकृत्य स्तोत्रग्रन्थानाम् आधारीकृत्य रचितमस्ति इति ज्ञातुं शक्यते। चर्चा एवं तु गवेषणाविषयम् अपि भविष्यति। इदानीं प्रश्नः आगच्छति, अस्य काव्यग्रन्थेषु इति मध्ये महाकाव्यानां प्रभावः परिलक्ष्यते वा न वा? तत्र अवश्यं लक्ष्यते, परन्तु महाकाव्यलेखकानां जगति प्रसिद्धः कालिदासस्य प्रभावः प्रमुखरूपेण लक्ष्यते। अत्र श्री सदाशिव प्रहराजः कालिदासस्य महाकाव्यस्य आधारेण स्तुतिमालिका ग्रन्थे श्री शिवस्तुति प्रकरणे वर्णयति, सम्मोहनेन बाणेन तस्य विचलितः शिवः नेत्राग्निना प्रचण्डेन भस्मीभूतं चकारतम्। इदं श्लोकम्, इदं वर्णनं तु कुमारं संभवस्य तृतीय सर्गे वर्णितं क्रोधं प्रभाह संहरं संहरते यावत् गिरः खे मरुतां चरन्ति इति श्लोक सहितं तु समानता साम्यं तु वर्तते इति दरीदृश्यते, प्रकाश्यते। अत्र कुमारसंभवे श्लोके वर्णितमस्ति, देवाः स्वर्गे उच्चारणं कृतवन्तः तदा शङ्करस्य तृतीय नयनात् प्रचण्ड नेत्राग्निना कामदेवं भस्मीभूतं चिकार। अत्र शिवस्य कोपः कीदृशः आसीत् इति तद्विषये तु वर्णितमस्ति। तत्स्वरूपं शिवस्तुति प्रकरणं तु श्री सदाशिव प्रहराज कृतेन अत्र लभ्यते, अत्र प्राप्यते। पुनश्च ग्रन्थे कार्तिकेयस्य तारकासुरवधविषये वर्णितमस्ति, भक्तामांश्च निष्कामः पूरयति शिवः सदा निर्धनोऽपि सदा भक्तान् धनीनः कुरुते मुदा। अस्मिन् श्लोके कालिदासस्य आधारेण वर्णितमस्ति, यथा शिव सर्वदा भक्तानां स्वस्य कामनां पूरयितुं समर्थाः हि भवन्ति इति। ये धनहीनाः सन्ति तेषां कृते धनं प्रयच्छन्ति, येषां कृते तु
कामनाम् इच्छन्ति तेषां कृते यत् कोऽपि कामनां सन्ति शिवः केवलं तेषां कामनां पूर्णं कर्तुं समर्थः भवन्ति इति। तत्सदृशं श्री सदाशिव प्रहराजः कालिदासेन बहुधा प्रभावितः अस्ति इति अस्माकं गवेषणायाः एकं प्रमाणमपि दृश्यते। सरलभावेन कोमलकान्तपदावली माध्यमेन कालिदास समं सः तु श्लोकानि रचितवन्तः। तदर्थं कालिदासस्य प्रभावः, कालिदासस्य महाकाव्यानां प्रभावः श्री सदाशिव प्रहराजस्य कृतीनाम् उपरि अस्ति इति प्रमाणीकर्तुं शक्यते उदाहरणतया। काव्यशास्त्रस्य अन्यतम शोध कार्यस्य विषयमस्ति अलङ्कार्य सौन्दर्य परिशीलनम्, अलङ्कारणं ज्ञानम्। अलङ्कार तु काव्यस्य आत्मरूपेण विद्यते इति आचार्य भामहेन उपस्थापितः प्रमाणितः। अलङ्काराः एव काव्यशोभां वर्धयन्ति। अलङ्काररहितं काव्यम् अस्माकं मनुष्य हृदय आह्लाद सृष्टिकरणार्थम् असमर्थः भवन्ति। अलङ्कारः एव काव्यानां सम्पूर्ति कर्तुं शक्यन्ते इति प्रसिद्ध मतामतम् अस्ति। श्री सदाशिव प्रहराजस्य कृतेषु काव्येषु स्तोत्रग्रन्थेषु अलङ्काराणामपि बहुधा उदाहरणानि लभ्यन्ते। अनुप्रास, यमक, रूपक, उत्प्रेक्षा अनेक अलङ्काराणां समागमम् अत्र लभ्यते। भक्त सर्वस्व ग्रन्थे सः उदाहरणतया लिखति निराकारं मोकारमूलं तूर्यं गिराज्ञान गीति तमीशं गिरीशं करालं महाकाल काल कृपालं गुणाकार संसार पारं नतोऽहम्। अत्र तु अनुप्रास अलङ्कारस्य प्रयोगः वर्तते, क्रियते सदाशिव प्रहराजेन। पुनश्च सौम्य सौम्यतरा शेष सौम्येभ्य स्तुति सुंदरी परापराणां परमा तु मेका परमेश्वरी। इदं तु श्रीदेवी महात्म्यम् इति स्तोत्रग्रन्थस्य श्लोकम् अस्ति। अत्र श्लोकग्रन्थे अनुप्रासस्य प्रयोगः लभ्यते। श्रीकृष्णचरिते अपि संक्षिप्त श्रीकृष्णचरिते अपि सः लिखति मारयितुं तु कृष्णं वै चासुरा स्तेन प्रेषितः। तत्रापि अनुप्रास अलङ्कारस्य समानशक्ति अलङ्कारम् अपि वर्तते। भक्त सर्वस्व ग्रन्थे सः लिखति ये नाचर्यन्ति गिरीशं समये प्रदोषो ये न अर्चितं शिवमपि प्रणमन्ति च अन्ये एतत् कथां श्रुतिपुटेर्न पिबन्ति मूढाः ते जन्म जन्मसु भवन्ति नराः दरिद्राः। अस्मिन् पद्ये प्रस्तुत अप्रस्तुत रूपेण शिवः दरिद्र नराः दरिदृश्यन्ते। अत्र लक्षण समन्वयेन समासोक्ति अलङ्कारस्य प्रयोगः क्रियते श्री सदाशिव प्रहराजेन। हनुमान अलङ्कारम् अपि बहु प्रसिद्धं भवति। संक्षिप्त श्रीरामचरिते उदाहरणतया सः लिखति लक्ष्मणस्य प्रशंसा वै भृशं रामस्तदा करोत् इन्द्रजीति मृतं विद्वि मृत एव स रावणः।
इति कथनेन पुत्रस्य मरणान्तरणं रावणः जीवितः अमृतवत् अमृतस्य आवश्यकता विषये किं वदति इति अत्र वर्णितमस्ति। अनुमान अलङ्कारस्य अत्र प्रयोगः भवति इति स्पष्टमुल्लेखः श्री सदाशिव प्रहराज महोदयेन। परिसंख्या इत्यादि अलङ्काराणामपि रूपक यमकादीनामपि अलङ्काराणां बहुधा बहवः प्रयोगः लभ्यते। यतोपि श्री सदाशिव प्रहराज महोदयेन कृतिषु विविध अलङ्काराणां संपूर्ण लक्षणैः सहितं वर्णनं गवेषणायाः एकम् आधारं भवितुं शक्यते इति मया अनुमीयते। रसतत्त्वं काव्यशास्त्रे रसस्य मूलं रसस्य आधारं तु मूलं भवति। विभाव अनुभाव व्यभिचरि भाव संयोगात् रसनिष्पत्ति काव्यस्य प्रयोजनं भवति रसनिष्पन्नं सहृदयानां हृदयम् आह्लादकरं यदि भवति काव्यमाध्यमेन तत् केवलं रसस्य माध्यमेन रसप्रयोगेण काव्यस्य सर्वस्वं भवति रस एव। काव्यशास्त्रे यत् महत्त्वं रसः प्राप्नोति तादृक् महत्त्वं तु अन्यानि तत्त्वानि तु प्राप्तुं न शक्यन्ते। तत्र अस्माकं भारतस्य नाट्यशास्त्र ग्रन्थे रसस्य विषये अनेक आलोचनां लभ्यते। तन्मध्ये तु अष्टविधरसाणाम् अथवा नवरसाणां विषये तु उल्लेखाः सन्ति। अष्टविधरसेषु अथवा नवविधरसेषु शान्तोऽपि एकं रसमस्ति इति परवर्ती काव्यकारेषु स्वीकृताः प्रसिद्ध टीकाकाराः अभिनवगुप्ताचार्येण शान्तरसस्य विषये बहुधा आलोचनां लभ्यते। श्री सदाशिव महाराजस्य अनेक ग्रन्थेषु भक्तिरसस्य अथवा शान्तरसस्य प्रभावः प्रयोगः प्राप्यते लक्ष्यते च। भक्तिरसः तु भरतमुनिना रचितं नाट्यशास्त्र ग्रन्थेषु अग्रहणीय, परन्तु परवर्ती काव्यकारेषु भक्तिः एव रसरूपेण स्वीकृताः आसीत् इति वयं सर्वे जानीमः। शान्तरसस्य उदाहरण प्रसंगे संक्षिप्त श्रीरामकृष्णचरिते श्री सदाशिव प्रहराजः लिखति आयाता फलविक्रेति कथयन्ति फलं नय बालकृष्णः स्वनं श्रुत्वा फलं क्रेतुं समुत्सुकः। अस्मिन् श्लोके बालकृष्णस्य स्वनं श्रुत्वा फलविक्रेति विक्रयार्थम् आगच्छति एवं कथयति हे कृष्ण फलं नय। अस्मिन् श्लोके स्थायी भाव समम् अर्थात् शान्तरसः भवति, शान्तरसस्य मूलं भवति। आलम्बनं भवति परमात्मचिन्तनं परमात्मस्वरूपम्, उद्दीपनं भवति स्थानविशेषः, अनुभावः भवति विक्रयविशेष अरुचिः कृष्णस्य दर्शनं, व्यभिचारः भवति उन्मादः। एकं तु फलविक्रेत्री फलविक्रयस्य मध्ये अरुचिः अस्ति, अपरं तु तस्याः रुचिः भवति कृष्णस्य दर्शने।
तदर्थं सम एव सम एव स्थायी भावः यतोपि शान्तरसस्य प्रवर्तनम् अत्र सदाशिव प्रहराजेन कृतमिति ज्ञायते। श्रीदेवी भागवत दर्पणे भक्तिरसस्य उदाहरण प्रसंगे सः लिखति गायत्री स्तुति प्रकरणं यथा माता चतुर्णां वर्णानां वेदांगानां च छन्दसां संध्या वंदन मंत्राणां तंत्राणां च विचक्षणाम्। अत्र कविः गायत्री देव्याः स्तुति प्रकरणे कथयति, हे देवी, वेदांगानां छन्दरूपेण त्वं प्रकटयसि, पुनश्च मंत्राणां तंत्राणां बीजरूपेण तिष्ठसि। अत्रापि निश्चितरूपेण भक्तिरसस्य प्रादुर्भावं लक्ष्यते इति। तथैव श्री गंगादेवी स्तुति प्रकरणे लिखति, प्रधानां स्वरूपा सा गंगा भुवन पाविनी विष्णु विग्रह संभूता द्रवरूपा सनातनी। श्री गंगा देवी स्वयं विष्णुः शरीरात् जाता, सदा सर्वदा सा पवित्रा, विद्या सनातनी रूपा सा भवति। सदाशिव प्रहराज महोदयेन अत्र भक्तिरसस्य अभिव्यञ्जन माध्यमेन गंगा देव्याः स्तुति इति प्रकरणं रचितम्। श्री सदाशिव प्रहराजस्य कृतिषु गुण रीति औचित्यस्य सम्बन्धम् अपि परिलक्ष्यते। अस्माकं काव्यशास्त्रेषु षट्सम्प्रदाय वर्तते, तत्र तु रीति संप्रदायस्य प्रवर्तकः भवति आचार्य वामनः। सः रीति आत्मा काव्यस्य मिति लिखितवान् अस्ति स्वग्रन्थे। भ्रमणेन काव्यालंकार सूत्रवृत्तौ रीतिः त्रयः प्रकारः दर्शिता, यथा वैदर्भी, गौडी, पाञ्चाली। ततः रुद्रटः तु अन्य एकः काव्यकारः। रीति तु चतुर्थ रीति मध्ये लापिः रीति इति योजयितवान्। तत्र तु रीतिना प्रयोगः काव्यस्य भाषा मध्ये संयोजना मध्ये शब्द संयोजना मध्ये प्रामुख्य रूपेण दरीदृश्यते। काव्यस्य आत्मा तत्व रूपेण रीति संप्रदायः अलंकार संप्रदायदेकं सोपानम् अग्रे तिष्ठति। तथापि रीतयः अवयः संस्थान विशेषवत् इति लिखनं तु लभ्यते। सदाशिव प्रहराजस्य कृतिषु मध्ये अन्यतमः श्री भुवनेश्वरी चरिते गौडी रीतेः प्रयोगः अपि लक्ष्यते, यथा किं वर्णयामि तव देवी चरित्रमेतत् यत् रक्षितमस्ति विषमे अत्र सुदर्शनोऽयं शत्रुहतौ सुबलिनो तरसा त्वयाद्य शक्तानुकंपी चरितं परमं पवित्रम्। अत्र गौडी रीत्या तु श्लोकस्य विरचनं भवति। संक्षिप्त श्रीरामचरिते पाञ्चाली रीत्या वर्णनमस्ति। पाञ्चाली रीत्या माधुर्य रीत्या तु वर्णनमस्ति। भक्ति सर्वस्व ग्रन्थे वैदर्भी रीत्या उदाहरणं लभ्यते इति। हृदय कमल मध्ये निर्विशेष निरीहं हरिहर विधिवेद्यं योगी विरध्या अनवज्ञं जनन मरण भीति भ्रंशी सच्चित्त स्वरूपं सकल भुवन विजं ब्रह्म चैतन्यं ईडे। श्लोकेस्मिन् भगवतः स्वरूपं वर्णितम् अस्ति। अत्र ओज गुणस्य प्रभावः शौर्य वर्णने अधिकं दृश्यते। वैदर्भी रीत्या अत्र व्यंजक युक्तानां पदानां तु प्रयोगः लभ्यते। तथैव गुणस्वरूपमपि काव्यशास्त्रे त्रिविध प्रकारकं लभ्यते, तथा माधुर्यम्, ओजः, प्रसादः,
संक्षिप्त श्रीरामचरिते ओजो गुणस्य स्वरूप प्रसंगे सः लिखति दित्यम्य विस्तृतेरः तुरीनो वीररसस्थिति। पुनश्च बाणेन पुनरम्येन छिन्नो वा हस्तु चापरः वाणद्वयेन वेच्छिन्नौ पादौ तस्य तु रक्षतः। तत्र तु ओजो गुणस्य छिन्न शब्दै छिन्न इति शब्दस्य प्रयोगवशात् पराक्रमस्य सूच्यते, ओजो गुणस्य सूचना भवति, वीररसस्य प्रसङ्गः अत्र भवति। तदोपि माधुर्य गुणस्य अपि भक्ति सर्वस्व ग्रन्थे अनेक ग्रन्थेषु अपि उल्लेखः। सदाशिवप्रहराजस्य कृतिषु छन्दसामपि परिशीलनं गवेषणाधारायाः अन्यतम केन्द्रः भवति। संस्कृतसाहित्ये विविधानां छन्दसां निर्माणप्रयोगयोः परम्परा लौकिकसाहित्यविकासपर्यन्तं देदीप्यमानमासीत् इति सर्वे जानन्ति। छन्दस्तु मात्रा एव आधारभूमयः। महाभारते रामायणे वेदेषु छन्दांसि प्रयुक्तानि भवन्ति। पिङ्गलस्य छन्दसूत्र अनुसारं वैदिकसूक्तेषु छन्दानां प्रयोगः लभ्यते। छन्दो मञ्जरी इति संस्कृतग्रन्थात् आधारीकृत्य लौकिकसंस्कृते अपि विविधानां छन्दसां प्रयोगः दृश्यते लभ्यते इति। संस्कृतसाहित्ये क्षेमेन्द्र महाकवेः छन्दशास्त्रे विषयिणाम् अनुभूते इति बहुमतामतं लक्ष्यते। अस्माकं पण्डितप्रवरः श्री सदाशिव प्रहराजस्य कृतिषु अपि विविध छन्दसां प्रयोगः, लौकिक छन्दसां प्रयोगः न तु वैदिक छन्दसां प्रयोगः लभ्यते, प्रमाणरूपेण प्राप्यते। संक्षिप्त श्रीराम श्रीकृष्ण चरिते तु प्रायशः अनुष्टुप छन्दस्य प्रयोगः अत्र यत्र कुत्रापि श्लोकानि तु लिखितमस्ति तत्र लभ्यते। अनुष्टुप छन्दसि प्रत्येकस्मिन् पादे 8 वर्णाः भवन्ति इति नियमः। प्रत्येकपादे 6 वर्णः गुरुः, पञ्चम्यश्च ह्रस्वो भवति, द्वितीये चतुर्थे पादे च 7 वर्णः ह्रस्वो भवति, प्रथमे तृतीये च 7 दीर्घो भवति इति नियमः भवति। तदनुसारम् अनुष्टुप छन्दसः उदाहरणं लभ्यते इति। यज्ञभङ्ग तदा वीराः कृतवन्तस्तु वानराः, यज्ञभङ्गे तु वै जाते क्रुधस्तु रावणीस्तदा। अत्र इन्द्रजीतो वधः वर्णना विषये अनुष्टुप छन्दसः प्रयोगः लभ्यते। तथैव देवकी वासुदेवयोः कारामुक्ति वर्णनं श्रीकृष्णचरिते तु वर्णितमस्ति। तत्रापि अनुष्टुप छन्दसा श्लोकानां रचना लभ्यते। श्रीदेवी भागवत दर्पणे वसन्ततिलक छन्दसः वर्णनं लभ्यते, यत्र उत्तप्तं खेमं रुचिरां रविचन्द्रवह्नि नेत्रां धनुः शभ युताङ्कुश पाशशलं रम्यै भुजेश्च दधतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुलेखाम्। अत्रापि वसन्ततिलका छन्दसः बहु सुन्दरतया श्री सदाशिव प्रहराज महोदयेन तु श्लोकस्य रचनां लभ्यते। उपेन्द्रवज्रा, इन्द्रवज्रा, वंशस्थम् इत्यादि
छन्दसि अपि स्तोत्र ग्रन्थानां श्लोकानां बहुधा रचना श्री सदाशिव प्रहराज महोदयेन कृतम्। श्री सदाशिव प्रहराज तु गवेषणा धारायाः एकं नूतनं प्रयोजनम् अत्र उपस्थापितवान्। यथा नूतनकाव्येषु नूतनस्तोत्रग्रन्थेषु पुराणादि महाभारत ऐतिहासिक ग्रन्थानां प्रभावः अस्ति वा न वा, तेषाम् उपाख्यानानां तु श्लोकमाध्यमेन उपस्थापनं कथं क्रियते। स्तोत्रकाव्ये महाकाव्यानां प्रभावः, श्लोकानां मध्ये छन्द अलंकार गुण रीति औचित्यादि काव्यशास्त्रस्य तत्त्वानां प्रयोगः अस्ति, कथम् अस्ति, कथं क्रियते। एवमपि सदाशिव प्रहराज कृतीषु महोदयस्य कृतिषु कथं क्रियते तदपि गवेषणायाः एकम् अनुसन्धानस्य एकं नूतन विषयवस्तुमपि भवितुं शक्यते। यत् अत्र उपस्थिताः शोधछात्राणां कृते एक उदाहरणरूपेण मार्गदर्शनरूपेण प्रहराज महोदयेन कृतं काव्यग्रन्थेषु अलङ्काराणां छन्दानां कीदृशं प्रयोगः अस्ति इति लक्षणतया अत्र लक्षणबहिर्भूतः लक्षणयुक्तः च कथं क्रियते, कथं भवति प्रयोगः भवन्ति इति शोधविषयः भवितुं शक्यते। इति विषयं तु आधारीकृत्य मया यत्किञ्चिदपि अत्र उपस्थापितवती। अत्र इदानीम् अहं तु मम शक्ति आधारेण प्रोफेसर सदाशिव प्रहराज महोदयेन तु बहु कृतिषु विस्तरतया काव्यतत्त्वस्य बहु धारा तु प्रवर्तितमस्ति। अत्र स्वल्पसमयमध्ये उपस्थापनं तु असम्भवः, परन्तु व्यासश्री परिवारस्य बहु भूयिषः धन्यवादपार्थी सदाशिव प्रहराज महोदयस्य कृतिषु गवेषणाधारामपि भवितुं शक्यते इति चिन्ता अस्माकं छात्रेषु मध्ये एकं ज्ञानं भवितुं शक्यते। तत् एवं विषयम् अत्र सत्रे तु मया माध्यमेन उपस्थापितं। बहु धन्यवादः इति उक्त्वा मम पुनर्वारं तु गुरुवर्येभ्यो विनम्र नमस्कारं कृत्वा विरमामि। धन्यवादः। बहु शोभनम्। वस्तुतः सुश्री जीतकीर्ति विदुषी अस्माकं सदाशिव प्रहराज महोदयानां ग्रन्थास्तु धर्मशास्त्रीय ग्रन्थाः काव्यमार्गे ते तु स्तोत्रकाव्यत्वेन परिचिताः। तानि ते ग्रन्थाः तत्रापि आलङ्कारिकविशेषं सम्यक्तया एव अत्र उपस्थापितं। कुत्र के अलङ्काराः भवन्ति, कुत्र रसः स्यात्, कुत्र स्थायी भावः कथं भवेत्, कथं च विभावः, कथम् अनुभावः,
छन्दसां प्रयोगः कथमस्ति? कालिदासीया धारा वर्तते प्रसाद गुणगुम्फिता सरस्वती सदा सर्वदा सहृदयानां हृदये कंदरे नृत्यति सहृदयानां प्रिया धारा भवति प्रसाद गुणगुम्फिता श्रृंगारमयी धारा अत्र भक्तिमयी काचित् धारा अनया सुश्री महोदया एव उपस्थापिता। सर्वत्रैव गवेषणं कर्तुं शक्यते, यतोहि ये अस्माकं प्रौढाः आचार्याः तेषां महान् अनुभवः वर्तते। अनुभवमध्ये तत्कालीन समाजस्य या स्थितिः तां स्थितिम् उदीकृत्य ते लिखन्ति। अतएव सदाशिव प्रहराज महोदयानां कृतिषु सामाजिक विश्लेषणम् एकं विषयम् उदीकृत्य गवेषणं कर्तुं शक्यते। सदाशिव प्रहराज महोदयानां ग्रन्थेषु भक्तिः इत्यपि विषयं स्वीकर्तुं शक्यते। सदाशिव प्रहराज महोदयानां ग्रन्थेषु धार्मिकं चिन्तनं सांस्कृतिकम् अध्ययनं च इति विषयम् उदीकृत्य अपि पर्यालोचनं कर्तुं शक्यते, गवेषणं कर्तुं शक्यते। सदाशिव प्रहराज महोदयानां स्तोत्रकाव्ये गुणविमर्शः, रीतिविमर्शः, अलङ्कारविमर्शः, वक्रोक्तिविमर्शः, औचित्यविमर्शः एतादृशः विषयाः अपि भवितुम् अर्हन्ति। अस्तु, सम्यक्तया एव मार्गदर्शनमनया कृतम्। एतदर्थं धन्यवादः। प्रशान्त महला महोदयाः प्रायशः कुत्रचित् व्यस्ताः सन्ति। सर्वेषां कृते वयं तावत् धन्यवादम् अर्पयामः। अत्र बहवः गुरवः विद्वांसः विद्यन्ते। गतिकृष्ण महोदयः, सुनीले देई महोदयः, नारायण नमोदरी महोदयः, मध्ये तु तिरुपति श्री ललिताराणी महोदया समागता, चक्रधर बेहरा महोदया अपि अस्माकम् इति श्री स्वाई वर्तते। लीना भोई, कुलदीप कुमार महोदय दिल्लीतः अस्माभिः संयुक्ताः सन्ति। सुनन्दा दे गवेषिका अल्लाहाबादतः अस्माभिः संयुक्ता वर्तते। अतएव सर्वेषां कृते धन्यवादं व्याहरामः। ये अत्र युक्ताः सन्ति, केचित् तु यूट्यूब् माध्यमेनापि संयुक्ताः सन्ति। सर्वेभ्यः धन्यवादवाक्यं व्याहरामः। इदानीं कालः समागतः। शान्तिमन्त्र उपस्थापनस्य पण्डा महोदयाः सम्प्रार्थ्यन्ते। शान्तिमन्त्रम् उपस्थापयन्तु। गतिकृष्ण न सन्ति वा पण्डा महोदयाः? सन्ति तो दृश्यन्ते। माकन्त पण्डा न दृश्यन्ते। अस्तु, तर्हि भवान् एव उपस्थापयतु। ॐ पूर्णमदः पूर्णमिदं पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ देहु शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि। ॐ शान्तिः शान्तिः शान्तिः। नमो नमः। इदानीं सर्वे अनम्यूट् कुर्वन्तु। विश्वकल्याणार्थमेव प्रार्थनां करिष्यामः। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः
सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। जयतु भारतम, जयतु संस्कृतम, जयतु अनुसंधानम, जयतु व्यासायम। सर्वेभ्य नमो नमः। ये सर्वेभ्यः नमो नमः। सर्वेभ्य धन्यवाद।